मित्राणि, तत्र संस्कृत छात्राणां शास्त्रीय आचार्य कक्षासु पठतां छात्राणां अथवा ततः पूर्वतनं कक्षासु प्राक्शास्त्री उपाध्याय इत्यादि साहित्य इत्यादि कक्षासु पठतां छात्राणामपि आहत्य पारंपरिक विद्यालयेषु पठतां संस्कृत छात्राणां आधुनिक विषयेषु अपि शिक्षणं भवेत् आंग्ल भाषायाम् अपि शिक्षणं भवेत् इति अस्माकं अपेक्षा अस्ति भवन्तः जानन्ति तर्हि एतादृशानां संस्कृत छात्राणां आंग्ल भाषा शिक्षणाय नूतनः पाठ्यक्रमः करणीयः तिरुपतिस्थेन राष्ट्रीय संस्कृत विश्वविद्यालयेन कश्चन प्रयत्नः कृतः अस्ति तदतिरिच्य अहं वदन्नस्मि सर्वैः अस्माभिः तत्र इतोपि अधिकं चिन्तनीयम् इत्येन कारणेन वदन्नस्मि किमित्युक्ते इदानीं ये संस्कृतछात्राः सन्ति तेषां आङ्ग्लभाषायाः आवश्यकता कारणद्वयेन अस्ति एका आवश्यकता एषा यत् सामान्य लोकव्यवहारं कर्तुं आङ्ग्लभाषा इति द्वितीया आवश्यकता संस्कृत वाङ्मयस्थ विषयान् शास्त्रीय विषयान् ते यदि आङ्ग्लभाषया तत्र वदेयुः आङ्ग्लभाषया विवरणं करणीयम् तर्हि तदर्थम् आङ्ग्लभाषा आवश्यकी भवति अपि च संस्कृतभाषया तेषां वाङ्मयस्थविषयाः शास्त्रीयविषयाः तैः ज्ञायते तैः ज्ञातान् विषयान् ज्ञातैः विषयैः वयम् आङ्ग्लभाषां पाठयामः चेत् पाठनं आङ्ग्लभाषायाः परन्तु आङ्ग्लभाषायाः पाठनाय विषयः विषयवस्तु संस्कृतस्य इति शास्त्रस्य भवतु कस्यचित् कमपि संस्कृतस्थविषयं स्वीकृत्य आङ्ग्लभाषया पाठनं आङ्ग्लभाषायाः पाठनं इति आङ्ग्लभाषया संस्कृतस्थविषयपाठनं इति अहं न वदन्नस्मि संस्कृतस्थविषय विषयेण तन्माध्यमेन आङ्ग्लभाषायाः पाठनं इति एवम् एतादृशप्रयोगः यदि भवत्सु कैश्चित् क्रियेत तर्हि संस्कृतछात्राणां कश्चन लाभः भवेत् अत्र विशेषतया ये संस्कृतानुरागिणः भवन्तः सन्ति भवन्तः आधुनिकविषयेषु तज्ञाः सन्ति आङ्ग्लभाषायामपि तज्ञाः सन्ति इदानीं गतेषु केषुचित् वर्षेषु भवद्भिः संस्कृतभाषाभ्यासः कृतः अथवा क्रियमाणः अस्ति नूतनतया भाषाभ्यासः कथं करणीयः इति इदानीं भवतां कल्पना जायमाना अस्ति संस्कृताभ्याससमये समानरूपेण भवन्तः भवदीयविषयेन न परन्तु संस्कृतस्थविषयेन आङ्ग्लभाषापाठनस्य प्रयोगान् कुर्वन्तु तदर्थं सामग्री निर्माणं करोतु कतिचन संस्कृतछात्रान् स्वीकृत्य पाठनं करोतु आवश्यकं चेत् छात्रान् वयं दद्मः तदर्थं संस्कृतविश्वविद्यालयजनाः अपि दातुं शक्नुवन्ति परन्तु तदर्थं सामग्री निर्माणं करणीयं संस्कृतवाङ्मयस्थविषयमाध्यमेन संस्कृतछात्राणां कृते आङ्ग्लभाषापाठनस्य पाठ्यक्रमनिर्माणं सामग्रीनिर्माणं पाठनस्य प्रयोगः इति एवं कश्चन नूतनप्रयोगः भवेत् एतेन संस्कृतछात्राणां लाभः भवेत् इति संस्कृतानुरागिषु भवत्सु मम निवेदनम्।